इदमधिदेवताभ्यो नमः। ओमग्निन्दूतं पुरो ददे हव्यवाहमुपब्रुवे देवान् आसादयादिह स्वाहा। इदं प्रतिदेवताभ्यो नमः। ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधिनन्दा निधिपतिगुं हवामहे वसोमम आहमजानि कृतं मातमजास्य कृतं स्वाहा। इदं पञ्चलोकपालेभ्यो नमः। ॐ त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुभवगुं शूरमिन्द्रं वयामि शक्रं पुरहूतमिन्द्रगुं स्वसिनो मघवधात्विन्द्रः स्वाहा। इदं दशदिक्पाल देवताभ्यो नमः। ॐ योगे योगे तवसरं वाजे वाजे हवामहे सखाय इन्द्रमूतये स्वाहा। इदं चतुष्षष्टियोगिनीभ्यो नमः। ॐ वास्तोष्पते प्रतिजाने जस्मान् स्वावेशो अनमेवो भवानः जत्वे महे प्रतितन्नो जुखस्वसन्नो भवति पदे सञ्चतुष्पदे स्वाहा। इदं वास्तोष्पतये नमः। ॐ वास्तोष्पते प्रतरणो न ईदिगयस्वानो गोभिरस्वे मिलिन्दो अजरासस्ते सखे श्यामपि देवपुत्रां प्रतितन्नो दुःखसन्नो भवति पदे सञ्चतुष्पदे स्वाहा। इदं वास्तोष्पतये नमः। ॐ वास्तोष्पते सग्मया सगुं सदाते सक्षीमहिरण्वया गातुमत्या पाहि क्षेम उत योगे वरन्नो जोजं पात स्वस्तिभिः सदा नः स्वाहा। इदं वास्तोष्पतये नमः। ॐ अमीवः वास्तोष्पते विश्वारूपण्यविसन्न सखा सुसेव इदिन स्वाहा। इदं वास्तोष्पतये नमः। ॐ नैष्पसमभिदन्नन्यमस्मात् वैश्वानरात् पुर एतारमग्नेः एमेनमृतन्नमृत अमृतं वैश्वानरं क्षेत्रजित्याय देवाः स्वाहा। इदं क्षेत्रपालेभ्यो नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्तादिषीमतः सुरुचो वेन आवह सबुध्ना उपमा सविषाः शतसजो निमशतसविवः स्वाहा। इदं ब्रह्मणे नमः। ॐ इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमशपागुं सुरे स्वाहा। इदं विष्णवे नमः। ॐ नमः सम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च स्वाहा। इदं शिवाय रुद्राय नमः।